हरिः ॐ। ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतो त इखवे नमः। बाहुभ्यामुत ते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तन्वाशन्तमया गिरिशन्ता विचाकशीः। जामिखुं गिरिशन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरितरतां कुरु माहिगोसेः पुरुखं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मग् सुमना असद। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखग आहिंश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव। असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चैनग्मुरुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखाग्मुहेडईमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नुदहार्जः सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके। अधो ये अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोराज्ञोर्जाम जाश्च ते हस्त एकवः पराता भगवो गप। विज्यन्धनुः कपर्दिनो विशल्यो बाणवाकुत अनेशन्नस्य जा एकव आभुरस्य निखङ्गधिः। जाते हेतिर्मेढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। परिते धन्वनो हेतिरसमान् वृणक्तु विश्वतः। अथो ज एकोधिस्तवारे असमन्निधेहितम्। अवतत्यधनुष्ट्वग् सहस्राक्षशते कुदे। निशीर्जशल्यानामुखा शिवो नः सुमना भव। नमस्त आयुधाय नातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिखः। मानस्तोकेतनये मान आयुखे मानो गोकुमानो अश्वे खुरीरिखः। मानो वीरान् रुद्रभामिनो बधीरिह विकमन्तः सदमित्वा हवामहे। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये। नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः। शक्पिञ्जराय द्विखीमते पथीनां पतये नमो नमो। हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो। बभ्लुशाय व्याधिने नानां पतये नमो नमो। भवस्य हेत्यै जगदां पतये नमो नमो। रुद्राय ततायिने क्षेत्राणां पतये नमो नमः। सूताय हन्त्यै वनानां पतये नमो नमो। रोहिताय स्तपतये वृक्षाणां पतये नमो नमो। भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो। मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम। उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः। कृष्णाय तया धावते सत्त्वनां पतये नमो नमः। सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो। निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो। निचेरवे परिचरायारण्यानां पतये नमो नमो। वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो। निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः। श्रीकायिभ्यो जिगाग्सद्भ्यो मुष्णदां पतये नमो नमो। सीमद्भ्यो नक्तञ्चरद्भ्यो विक्लिन्दानां पतये नमः। नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम। इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नम। आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम। आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो। विश्रेजद्भ्यो विद्यद्भ्यश्च वो नमो नमः। स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः। शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः। सभाभ्यः सभापतिभ्यश्च वो नमो नमो। श्वेभ्यो स्वपतिभ्यश्च वो नमो नम। आव्याधिनीभ्यो विविध्यन्तिभ्यश्च वो नमो नम। उगणाभ्यस्त्रगुंहतिभ्यश्च वो नमो नमो। गणेभ्यो गणपतिभ्यश्च वो नमो नमो। भ्रातेभ्यो भ्रातापतिभ्यश्च वो नमो नमो। गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो। विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः। सेनाभ्यः सेनानिभ्यश्च वो नमो नमो। रथिभ्यो अरथेभ्यश्च वो नमो नमः। क्षत्रिभ्यः संग्रहीत्रेभ्यश्च वो नमो नमो। महद्भ्यो अर्भकेभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः। कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो। निकादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः। श्वनिभ्यो मृगयुग्भ्यश्च वो नमो नमः। श्वभ्यः श्वपतिभ्यश्च वो नमो नमो। भवाय च रुद्राय च नमः। शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च पित्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिबिविष्टाय च नमो मे दुष्टमाय चेखुमते च नमो रसवाय च वामनाय च नमो बृहते च परिखीयसे च नमो वृद्धाय च समृद्धे च नमोऽग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्म्याय च बसवन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्हाय च नमो जघन्याय च भुन्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय चावसान्याय च नमः उर्वर्जाय च खल्याय च वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुखेणाय च शूरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमृशाय च नमो निखङ्गिणे चेकुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कुप्याय च वट्याय च नमो वीर्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो बर्ख्याय च नमो वात्याय च रेखम्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च पार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः शक्र्याय च फेन्याय च नमः सिकत्याय च प्रभाष्याय च नमः तिग्शिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमः इरिण्याय च प्रपथ्याय च नमो व्रजाय च गोष्ठ्याय च नमस्तल्याय च गेशाय च नमो हृदयाय च निवेक्याय च नमः काट्याय च गह्वरेष्ठाय च नमः सुख्याय च हरित्याय च नमः पाग्सभ्याय च। च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नम उद्गुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नम इकुकृद्भ्यो धनुककृद्भ्यश्च वो नमो नमो वः किरिकेभ्यो देवानाग्निहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षीणत्केभ्यो नम आनिरेहतेभ्यः ग्रापे अन्धसस्पते दरिद्रनीललोहित आसाम्रजानां मेघा पशूनां भेर्मारोन्मोचनः किञ्चन ममद इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरा महेमतीः यथा शमसद्विपदे चतुःपदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखजी शिवारुतस्य भेखजी तयानो मृडजीवसे परिणो रुद्रस्य हेतुर्भृणुक्तो परित्वे खस्य दुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तनुख्वमेहस्तोकायतनयाय मृड मीदुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय वृत्तिं वसान आचरपिनाकं बिभ्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुहेतयोन्यमसमन्निवपन्तु ताः सहस्राणि सहस्रशो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्याम् तेखाग्सहस्रयोजने पधन्वा नितन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवा अधि एकाग्सहस्रयोजने वधन्वा नितन्मसि नीलग्रीवाः शितिकण्ठादिवग्मुरुद्रा उपश्रिताः एकाग्सहस्रयोजने वधन्वा नितन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः एकाग्सहस्रयोजने वधन्वा नितन्मसि जे वृक्षे कुशपिञ्जरा नीलग्रीवाभिलोहिताः एकाग्सहस्रयोजने वधन्वा नितन्मसि जे भूतानामधिपतयोऽभिशिखासः कपर्दिनः एकाग्सहस्रयोजने वधन्वा नितन्मसि जे पथां पथिरक्षय ऐलवृदा आयुर्जुधाः एकाग्सहस्रयोजने वधन्वा नितन्मसि जे तीर्थानि प्रचरन्ति शिखाहस्तानि खङ्गिणः एकाग्सहस्रयोजने वधन्वा नितन्मसि जेन्ने कुविविध्यन्ति पात्रे कुपिबतो जनान् एकाग्सहस्रयोजने वधन्वा नितन्मसि ज एतावन्तश्च भूयाग्सश्च दिशो रुद्रावितस्थिरे एकाग्सहस्रयोजने वधन्वा नितन्मसि। नमोऽस्तु रुद्रेभ्यो जे दिवि जेखाम्बरेखमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेजन्दिग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः। नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जेखाम्बात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेजन्दिग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः। नमोऽस्तु रुद्रेभ्यो जे पृथिव्याञ्जेखा मन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेजन्दिग्मोजश्च नो द्वेष्टितमेखाञ्जम्भे दद्मः। ॐ स्वाहा ॐ भुवः ॐ।